पूर्वे साध्या सन्ति देवा अद्य सम्भूतः पृथिव्यैरसा विश्वकर्मणः वर्तताधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानदग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं नमस्तु पारे सर्वाणि रूपाणि विजित्य धीरः नामानि कृत्वाभिवधन्यस्ते धाता पुरस्ताद्यमुदाधार चक्रः प्रविद्वान् प्रतिशश्च तस्रः तमेवं विद्वान् अमृतैः भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमजन्त देवास्तानि धर्मानि प्रथमान्या ॐ न कर्मणा न प्रजया धनेन च नैके अमृतत्वमानशुः परेण नाकं निहितं गुहायां बिभ्राजते तद्यतयो विशन्ति वेदान्तविज्ञानसुनिश्चितार्थात् सन्न्यासयोगाद्यतयः शुद्धसत्त्वा ते ब्रह्मलोकेषु परा अन्तकाले परामृतात् परिमुच्यन्ति सर्वे दशरं हि पापं परमेश्वरं यत्पुण्डरीकं पुरमध्य तत्रापि गगनं विशोकस्तस्मिन् यदन्तस्तदुपासितव्यम् यो वेदादौ स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीलस्य यः परस्वमहेश्वरः गुरवे सर्वलोकानां विषये भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरु परम्पराम् श्रुतिस्मृतिपुराणानामालयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करं शङ्करं लोकशङ्करम् ॐ